वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। द्वितीये सर्गे अस्माभिः किञ्चित् 13 श्लोकपर्यन्तम् अधीतं, यत्र राजा दिलीपः सुदक्षिणा च नन्दिन्याः पूजां कृत्वा वसिष्ठाश्रमात् राजा गां मुमोच। ततः अनन्तरं राजा दिलीपः अपि धेनोः पश्चात् नाम अनुपदं सः पृष्ठतः एव वर्तते। यत्र यत्र धेनुः गच्छति तत्र तत्र राजा अपि गच्छति। धेनोः रक्षणम् इति राज्ञः मुख्यकर्तव्यम्। अधुना द्वयोः अपि तत्र वने आगमनं भवति। तेषां स्वागतार्थं यथा राजा वर्तते इति कृत्वा राज्ञः स्वागतार्थं यथा पौरकन्याः प्रासादे भवन्ति अथवा नगरेषु भवन्ति, राजा आगच्छति इति कृत्वा तस्य स्वागतं ते कुर्वन्ति। तद्वदेव अधुना राजा वनं प्रविष्टवान्। वने अपि राज्ञः स्वागतं भवति। तत्र स्थितानां लतादिवृक्षादिभिः तत्र राज्ञः स्वागतं कृतम्। एतत् सर्वम् अस्माभिः अधीतमेव। अधुना राजा यदा वनं प्रविष्टवान् तदा वनमध्ये स्थितिः कीदृशी आसीत् तस्य विषये किञ्चित् चिन्तनम् अधुना पश्यामः। अयं श्लोकः दृष्टः एव। वायुः, वनदेवताः सर्वमपि राज्ञः स्वागतं कृतवन्तः। 14 श्लोकः अधुना। शशाम वृष्ट्यापि विनाम्रवाग्नि राशिद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वनं गोप्तरि गाहमाने क्षम्यताम्। शशाम वृष्ट्यापि विनादवाग्निः आसीद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेष्वधिको बबाधे तस्मिन् वनं गोप्तरि गाहमाने। शशाम वृष्ट्या अपि विना दवाग्निः आसीद्विशेषा फलपुष्पवृद्धिः ऊनं न सत्त्वेषु अधिकः बबाधे तस्मिन् वनं गोप्तरि गाहमाने। उच्यते गोप्तरि। गोप्तरि नाम यः प्रोटेक्टर वर्तते। तस्य श्लोकस्य सरलः अर्थः एवं वर्तते। When the king Dilip entered into the forest, what happened? Without raining, that davagni, what we say, forest, that fire, that got calmed down. Shashama. And what happened? Suddenly, even though there was not proper season, but still there was the vruddhi of pushpa, phala, etc., etc. And when Raja entered into the forest, what happened? Even there were animals like Himsra Pashu, but they don't attack on Unam, means lower animals. Siya used to stay with Harina like that. Nababadhe. So this is the main idea. Now let's see word by word. Shashama vrishtyaapi vina davagnihi. That is first sentence. Goptari tasmin vanam gahamane sati. Sati saptamyaha प्रयोगः मया पूर्वमेव पाठितः। भवन्तः एकवारं नियमान् पश्यन्तु। गोप्तरि, one who is protector, गोप्ता, सप्तमी विभक्ति भवति गोप्तरि। तस्मिन् गोप्तरि वनं गाहमाने सति, यदा गोप्ता वनं प्रविष्टवान्, राजा दिलीपः वनं प्रविष्टवान्, तदा वृष्ट्या विना अपि, वृष्टिं विना इत्यपि कर्तुं शक्यते। विना शब्देन सह द्वितीया अपि कर्तव्या, तृतीया अपि कर्तव्या।
तत्र तादृशाः नियमाः सन्ति। वृष्ट्या विना अथवा वृष्टिं विना अपि दवाग्निः शशाम। तत्र शशाम इति पदं मया वस्तुतः अहं विस्मृतवान् इति मन्ये। दवाग्निः शशाम, अत्र शशाम इति पदं भवेत्। अधुनैव स्थापयामि किमर्थम् अनन्तरम्। अग्रिमा पंक्ति वर्तते, तावत् कुर्मः, अग्रिमां पंक्तिं प्रति गच्छामः। गोप्तरी तस्मिन् वनं गाहमाने सति फलपुष्पवृद्धिः, पुनः तत्र टाइपो अस्ति एव, अस्तु अधुनैव करिष्यामि। शशाम इति एकं, फलपुष्प इति भवेत् खलु। अस्तु, यत्र यत्र दोषाः सन्ति तत्र युगपत् एव सर्वं कुर्मः। किमस्ति अधुना? उच्यते गोप्तरी तस्मिन् वने प्रविष्टे सति, यदा सः राजा वनं प्रविष्टवान् तदा विदौट् रेनिंग that Davagni got calmed down. Phalapushpa Vriddhi Vishesha Asit. Even though there was no proper season, without that season there was lot of growth of fruits and flowers. Tatah Satveshu Adhikah Unam Nababhade. Satveshu means Jantushu, Kshudra Jantushu. Adhikah Balavan यह जंतु प्राणी सह ऊनम, ऊनम नाम यह दुर्बलः वर्तते, तम दुर्बलम हरणादिकं न बबाधे। व्याघ्रादि यह बलवान पशुः वर्तते, सह बलवान पशुः हरणादि दुर्बल पशून् न बबाधे, बाधादिकं न कृतवान्, तेषां हननं न कृतवान् इति राज्ञः प्रभावः अत्र प्रतिपाद्यते। तदेव संजीवनी टीकां पश्यामः। गोप्तरी तस्मिन् राज्ञी सति सप्तम्याः प्रयोगः। पुनः स्ट्रक्चर पश्यन्तु यथा मया उच्यते। रामः यदा रामः वनं गच्छति तदा दशरथः मृतः भवति। तस्य एव सति सप्तमे मध्ये प्रयोगः यथा क्रियते, रामे वनं गते सति दशरथः मृतः। इन द सेम वे गोप्तरी राज्ञी वनं प्रविशति सति गाहमाने सति वृष्ट्यां विनापि दवाग्नि शशाम इति अर्थः। तदेव वाक्यत्रयमस्ति। किं किं what happened actually? Three things happened. Without raining, fire got calmed down. Without any great season or particular season, the growth of fruits and flowers was there, is what's seen. And one more thing, there were animals, even though they were strong, they were capable to kill others, but they were not killing. That is how this shloka goes, 14th one. Now let's move to next. तात्पर्यम् एवमेव, जगत् पालकः यः दिलीपः तस्य प्रभावाधिक्येन वनस्य वातावरणम् अतिशयं चित्रं सुखावहं च जातं समीचीनं जातम् इति अर्थः। अग्रिमा संचारपूतानि दिगन्तराणि कृत्वा दिनान्ते निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभापतंगस्य मुनिश्च धेनुः। पदच्छेदं करोमि। संचारपूतानि दिगन्तराणि कृत्वा दिनान्ते, दिनस्य अन्ते दिनान्ते, निलयाय गन्तुं प्रचक्रमे पल्लवरागताम्रा प्रभा पतंगस्य मुनेश्च धेनुः। वस्तुतः पदच्छेद इत्यादिकं सरलमेव, तत्र किमपि नास्ति। पल्लव राग ताम्रा उच्यते। पल्लव इत्यस्य नूतन पल्लवानि यानि भवन्ति, तस्य आम्रपल्ल मंजरी यदि दृष्टं स्यात्, तत्र आम्रवृक्षस्य नूतन पर्णानि यदि दृष्टानि, तत्र तस्य यः रागः, तस्य यः रङ्गः वर्तते, तादृश ताम्रवर्णा
वस्तुतः अधुना समयः एकतर श्लोकः एवं ज्ञातव्यः यत् सायङ्कालसमयः, सायङ्काले दिक् अथवा दिशा कथं भवति, रक्तिमा भवति इति अर्थः। सर्वत्र रक्तिमा रक्तवर्णः तत्र प्रसरति, किञ्चित् ताम्रता तत्र वर्तते, सायङ्कालीन तत्र शोभा। गोः नाम अस्या नन्दिन्याः वर्णः अपि कीदृशः, तादृशः एव इति उच्यते। पल्लवरागताम्रा पतङ्गस्य प्रभा, पतङ्गनामकं किं सूर्यः इति अर्थः, पतङ्गस्य सूर्यः इति अर्थः भवति। पतङ्गस्य प्रभा नाम सूर्यस्य प्रभा। मुनेः धेनुः तद्वदेव का वर्तते, धेनुः वर्तते। धेनोः अपि शोभा कीदृशी वर्तते, यथा पतङ्गस्य शोभा वर्तते, सूर्यस्य शोभा वर्तते। कीदृशी पतङ्गस्य शोभा भवति, पल्लवरागताम्रा, तद्वदेव वर्णः धेनोः अपि अस्ति। अधुना यथा सूर्यस्य प्रभा वनं प्रविशति, सर्वासु दिक्षु प्रविशति, तद्वदेव एषा धेनुः अपि दिगन्तराणि प्रविशति। धेनुः दिगन्तराणि सञ्चारपूतानि कृत्वा दिनान्ते इति भवति। अत्र पुनः दिगान्ते इति अभूत्, दिनान्ते। किम अभवत्, यथा सूर्यप्रभा किं करोति, सर्वासु दिक्षु प्रविशति। किमर्थं, पावनी कर्तुं, सर्वाः पूताः भवन्तु, पवित्री भवन्तु इति तात्पर्यं। तद्वद् धेनोः अपि किमपि कार्यं करोति। किं कार्यं करोति, सा वनं प्रविशति, किन्तु यत्र यत्र गच्छति तत्र तत्र जनान्, तत्र स्थान् प्रदेशान् पावयति, सा प्रविशति इति अर्थः। एतत् सर्वं कृत्वा दिनान्तः यदा भवति, दिवसस्य अन्तः यदा भवति, तदा दिनान्ते निलयाय गन्तुं प्रचक्रमे। अधुना पश्यन्तु किं किम् अस्ति, सूर्ये आकाशे सूर्यः सञ्चरतः वर्तते, तस्य सूर्यस्य कान्ति दिशाम् अथवा दिशं पवित्रीकृत्य सायङ्काले पुनः निलयाय गच्छति। का प्रभा, सूर्यस्य प्रभा। तादृशी एव प्रभा इव एषा धेनुः अपि ताम्रवर्णीया अस्ति। एषा अपि किं करोति, दिशं पवित्रीकरोति, दिशः पवित्रीकरोति। ततः अनन्तरं दिन अन्तः, यथा दिनान्ते सायङ्काले सूर्यस्य प्रभा यथा निलयाय गच्छति, स्वगृहं गच्छति, नाम शान्ता भवति, तद्वत् एषा किं करोति, एषा अपि वसिष्ठाश्रमाय गच्छति इति उभयत्र साम्यता वर्तते। दिलीपस्य धेनुः तथा वसिष्ठस्य धेनुमध्ये तत्र साम्यता वर्तते। मल्लिनाथं पश्यामः। पल्लवस्य रागः वर्णः पल्लवरागः, षष्ठी तत्पुरुष। पल्लवरागः नाम किं, पल्लवस्य रागः पल्लवरागः। रागः नाम किं, वर्णः, कलर् इति अर्थः। तस्य कृते शब्दः दीयते, रागो अनुरक्तौ मात्सर्ये केशादौ लोहितादिषु इति शाश्वत। राग इति शब्दस्य बहवः अर्थाः सन्ति। के अर्थाः, रागः नाम अनुरक्तः, ही इज अटैच्ड, इवन दो राग मीन्स मात्सर्य also. रागः also means केश आदौ, केश इत्यस्य कृते अपि रागः शब्दः उपयुज्यते। लोहित इति अर्थेषु अपि रागः वर्णः, रक्तवर्णः, लोहितवर्णः इत्यस्मिन् अर्थे अपि रागः शब्दः उपयुज्यते। अत्र कः अर्थः स्वीकृतः, लोहित अयम् अर्थः स्वीकृतः, एते अर्थाः त्यक्ताः। What is मात्सर्य? दोषः भवति खलु, मात्सर्यता, द्वेष। ओ मात्सर्य, तस्मिन् अर्थे अपि रागः इति शब्दः उपयुज्यते, दोषादिषु उपयुज्यते इति शाश्वत। एते सर्वेपि समानार्थिनः शब्दाः, किन्तु तत् समानार्थिनः, राग इत्यस्य अर्थाः, किन्तु तेषु अर्थेषु एकः एव अर्थः अत्र स्वीकर्तव्यः, सः वर्तते लोहितः। राग नाम रक्तवर्णः इति अत्र अर्थः। अनुरक्ति इत्यादिकम् अत्र अर्थः न स्वीकर्तव्यः। तद्वत्
रक्तवर्ण इव ताम्रा भविष्यति पल्लवराग ताम्रा कर्मधारय समास सह एव पल्लवरागः एव ताम्रा इव ताम्रा इति पल्लवराग ताम्रा का पतंगस्य प्रभा पतंग नाम किं सूर्यः पद्भ्यां गच्छति इति पतंग सुप्रभा कान्तिः पतंगः पाक्षसूर्ययोः इति शाश्वत पक्षी विशेष एक पतंगः नामकः एक कीटविषयक अथवा पक्षी विशेषः अपि अस्ति बहु प्रसिद्धः तस्य वारं वारं बहुवारं तस्य चिन्तनं ज्ञानेश्वरी मध्ये आगच्छति अन्यत्रापि मया बहुवारं श्रुतं पतंगः नाम्नः कीटकः सः दीपं यदा पश्यति तदा सः दीपं नाशयितुं तत्र प्रविशति वेगेन प्रविशति तस्य नाम निर्वापनं सः करोति किन्तु दीपेन सः अपि नष्टः भवति तादृशाः जनाः भवन्ति तत्प्रकारकाः जनाः नाम मम किमपि भवति चेत् भवतु किन्तु अहं तं नाशयामि एव इति प्रतिज्ञाम् एव कुर्वन्ति ते अधम जनाः मेरा कुछ भी हो जाए चाहे मेरा जितनी ज़मीन है वो बिक जाए लेकिन मैं उसको मार के रहूँगा ऐसे बिना कारण प्रतिज्ञा कर लेते हैं और लाइफ बर्बाद कर लेते हैं जो भी है किन्तु अत्र पतंग इत्यस्य सूर्यः इति अर्थः स्वीकृतः शाश्वत मध्ये इदम् अर्थः उपलभ्यते तद्वत् मुनेः धेनुः अपि यथा सूर्यस्य प्रभा दिशः पावनी करोति तद्वदेव मुनेः धेनुः वसिष्ठमुनेः धेनुः दिगन्तराणि दिशाम् अवकाशान् संचारेण यत्र इतस्ततः गमनेन पूतानि नाम शुद्धानि करोति संचारपूतानि संचारेण पूतानि करोति गमनेन शुद्धं करोति इति अर्थः तत्कृत्वा किं दिनान्ते सायंकाले निलयाय नाम अस्तमयाय एकतर प्रभा अस्तमयाय गच्छति धेनुपक्षे किं धेनुः आलयाय गच्छति गोशालां प्रति गच्छति आलयाय च गन्तुं प्रचक्रमे इतः इति उपमा कालिदासस्य वर्तते धेनुः कीदृशी सूर्यप्रभा इव इति तत्र व्हाट इज प्रचक्रमे गतवती गन्तुं सा आरब्धवती इति अर्थः प्रचक्रमे नाम सा गतवती इति अर्थः अत्र उभयत्रापि पावनत्वं पावकत्वं वर्तते उभयत्रापि संचरणशीलत्वं वर्तते उभयत्रापि वर्णसाम्यः वर्तते उभयत्रापि सायंकाले यथा गमनं भवति नाम सायंकाले प्रभा अपि शान्ता भवति अस्तमयाय गच्छति तद्वत् एषा अपि धेनुः अपि सायंकालसमये कुत्र गच्छति आलयाय गच्छति उभयत्र साम्यता वर्तते अग्रिमः श्लोकः तां देवता पितृतिथि क्रियार्थाम् अन्वग्ययौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षात् विधिनोपपन्ना बहु समीचीनः श्लोकः पदच्छेदमेकवारं पश्यामः तां देवता पितृ अतिथि क्रियार्थाम् अन्वग् ययौ मध्यमलोकपालः बभौ च सा तेन सतां मतेन श्रद्धेव साक्षात् विधिना उपपन्ना अधुना प्रसंगः कः प्रसंगम् अवगच्छन्तु सायंकालसमयः जातः इति कृत्वा धेनुः अधुना वसिष्ठाश्रमं प्रविशति किन्तु सा एकाकी न राजा दिलीपः अपि तस्याः पृष्ठतः अस्ति एव अधुना उभावपि तत्र आश्रमं प्रविशन्ति तेषाम् उपमा अधुना दीयते कथं यथा विधिः भवति अनुष्ठानं भवति अनुष्ठानं श्रद्धया विना पूर्णं नास्ति खलु तद्वत् राजा यथा यत्र यत्र विधिः भवति तत्र तत्र श्रद्धा अपि आवश्यकी आस्तिक्य बुद्धिः आवश्यकी तद्वदेव एषा
राजा दिलीपः एषा कामधेनु च दृश्यते। तस्य वर्णनम् अधुना क्रियते। अधुना मध्यमलोकपालः, मध्यमः लोकः नाम अयं किं भूलोकः, मध्यम नाम भूलोकः, भूलोकः तस्य पालकः कः, राजा दिलीपः। मध्यमलोकस्य पालकः प्रोटेक्टर इज राजा दिलीपः। तां नाम किं, धेनुं, किन्तु कीदृशीं धेनुं, मध्यमलोकपालः ययौ गतवान् इति अर्थः। कुत्र गतवान् तत्सर्वम् अत्र उच्यते। अधुना मध्यमलोकपालः ययौ, कीदृशौ ययौ, अन्वग् ययौ। अन्वग् नाम किम्, अनुपदं, पृष्ठतः ययौ, पीछे पीछे गए, अनुपदं ययौ, अन्वग् ययौ इति अर्थः। कस्याः अन्वक् उच्यते, ताम् अन्वक्, तां धेनुं, कीदृशीं धेनुं, देवता पितृ अतिथि क्रियार्थाम्। अत्र यस्याः प्रयोजनम्, अर्थ नाम प्रयोजनं, यस्याः धेनोः प्रयोजनं किमस्ति, देवता पितृ अतिथीनां याः क्रियाः भवति, देवादीनां कृते यागः, पितृ आदीनां कृते श्राद्ध आदि, अतिथीनां कृते दानम् इत्यादिकं यत् कर्तव्यं भवति, याः क्रियाः भवति, तदेव अस्याः प्रयोजनं। नन्दिन्याः वसिष्ठवर्यः किं प्राप्नोति स्म, यदा कश्चन देवता आगच्छति, देवता इत्यादीनां कृते दुग्धम् इत्यादिकं सर्वं, गोमयं यद् आवश्यकं तत्सर्वं धेनुः दास्यति स्म, तदासीत् एकं प्रयोजनं। पितृ इत्यादीनां कृते, श्राद्धादीनां कृते अपि गोमयम् इत्यादिकं ददाति स्म, दुग्धं वा घृतं वा सर्वं। यदा कश्चन अतिथिः आगच्छति, अतिथीनां कृते पुनः सा तु कामधेनोः सुता आसीत् इति कृत्वा सर्वं सा प्रददाति स्म, तदेव तस्याः प्रयोजनमासीत्। तां देवता पितृ अतिथि क्रियार्थां धेनुं, तां धेनुं he followed that cow. अग्रिमा पंक्ति वर्तते, तेन, because of that action, सा सतां मतेन विधिना उपपन्ना श्रद्धा इव बभू, as though it appeared like Shraddha is followed by Vidhi, or Vidhi is followed by Shraddha. In the similar way, we can take here. She looked like a faith incarnate when accompanied by observance of Vidhi. That how we can say. So let's see Sanjivani Tika, Mallinath Tika. मध्यम लोकपालः भूपालः, भुवः नाम भूम्याः पालकः भूपालः, तत्पुरुषः, भूमिपतिः अथवा भूपालः भूपतिः इति। देवता पितृ अतिथीनां क्रियाः, याग श्राद्धदानानि याः क्रियाः, ताः क्रियाः एव अर्थः नाम प्रयोजनं यस्याः, that is only purpose of that cow. Tam of that cow, for that cow, or he followed that cow, that is the meaning. Here anvak means what? Anvaksham anuge anupadam iti klibam avyayam. Anvak, this is the avyayanta shabda, it is indeclinable word, which means anupadam, after, right? Anupadam, after, following, he followed each padam of that cow. Iti amaraha. Satam matena sadbihi matena means what? Others consider that, what consider, that is next line. Before that they say gati buddhi pratyavasanartha shabda karma karma pranam ityadikam sarvam vartamane kta pratyayah kritah vartate. Satam matena iti vastutah tatra sadbihi matena iti bhavet, sadbhir matena iti bhavet, sadbihi evam sadbhim iti na, अत्र सद्भिः इति भवेत्। सतां मतेन नाम किं,
सतामिति षष्ठी विभक्ति उपयुक्ता वस्तुतः मत तृतीयान्त तत्र विभक्ति भवेत् यतोहि यत्र कुत्रापि कृत प्रत्ययान्तरूपम् उपयुज्यते तत्र सर्वदापि तृतीया विभक्ति भवति इति तत्र भवति खलु। यथा रामेण पठितं तद्वत् अत्र किं भवेत् सद्भिः मतम् इति भवेत्। किन्तु षष्ठी अपि कर्तुं शक्यते, तत्र सूत्रम् इत्यादिकं सर्वं वर्तते। सतां मतेन इति षष्ठी कृता, सतां मतेन अर्थः समानमेव सद्भिः मतेन, तस्य च वर्तमानि इत्यनेन षष्ठी कृता। अत्र सूत्रम् एव प्रदत्तं मल्लिनाथेन। तेन नाम राज्ञा उपपन्ना युक्ता सा धेनु। राज्ञा उपयुक्ता उपपन्ना या धेनु वर्तते सा कथं मता, हाउ इट वाज कंसिडर्ड सतां मतेन इन द ओपिनियन ऑफ सत सज्जन पुरुष विधिना, विधि नाम अनुष्ठानेन उपपन्ना साक्षात् प्रत्यक्षा श्रद्धा आस्तिक्य बुद्धि इव बभौ, as though it appear like vidhi along with shraddha. So as it looks like vidhi appears along with shraddha, in the similar way the cow is appearing along with Raja Dilipah. एतदपि पठनीयम्। एतत् सरलं कृतं। देवयज्ञं पितृश्राद्धम् अतिथिभ्यः दानं च इति क्रियात्रयः इति क्रियात्रयस्यापि साधनीभूता नन्दिनी धेनुः। इट इज द मेन or instrument for getting all this kind of kriyatraya. Yaj श्रद्धा दान martyanam kartavyah. So we have to actually perform yajana, shraddha, dana kriya we have to do, because we are martya people. We are going to die one day and we are going to survive on these only. That's how we have to do that. Sadbihi bhavitah. Sadbihi means sajjana people, they consider what Raja Dilipah dhenvaha sah tatha ashobhata. He shine along with that dhenu. How? Yatha sadbihi acharitah यज श्राद्ध दानादि अथवा याग श्राद्ध दानादि विधि श्रद्धया सहित शोभते। यथा श्रद्धया सहित विधि शोभते, किमपि अनुष्ठानं शोभते, तद्वद् एव राजा दिलीपः धेन्वासः अशोभत। That is the meaning. सपल्लवोत्तीर्णवराहयुथान्यावासवृक्षोन्मुखबर्हिणानि मृगाध्यासितशाद्वलानि शामायमानानि वनानि। किमपि तत्र मिसिंग वर्तते इति मन्ये। किं मिसिंग वर्तते? तो भवत्यां पुस्तके किमपि अस्ति वा? भवत्याः पुस्तके अस्ति वा किमपि? मृगाध्यासितशाद्वलानि, एकः शब्दः, अनम्यूट करोतु। ययौ is missing in the front of Mugadya. अच्छा, हाँ, that's how I was. ययौ मृगाद्या शीतशाद्वलानि श्यामायमानानि वनानि पश्यन्। अधुना तत्र पूर्णम्। तदेव मया ओके। ययौ मृगाध्यासितशाद्वलानि वनानि पश्यन्। अतिशय सरलं वर्तते। सः राजा दिलीपः वनानि पश्यन् ययौ गतवान् प्रविष्टवान् इति अर्थः। ययौ नाम गतवान् वस्तुतः। ययौ गतवान्। कः ययौ? राजा दिलीपः। सः ययौ किं किं पश्यन्तः? सः ययौ वनानि पश्यन्। किन्तु कीदृशानि वनानि? शामायमानानि।
शामायमानानि वनानि पश्यन् सः ययौ इति अर्थः। किंतु शामायमानानि, शामायमानी मतलब जो ब्लैक कलर के उसका रंग अपीयर हो रहा था वैसे वाले। क्यों ऐसा क्यों हो रहा था? पल्वल पल्वल नाम मया पूर्वमेव उक्तं, यत्र पल्वलं नाम यत्र जलम् इत्यादिकं भवति, जलाशय, स्मॉल पॉन्ड्स, पल्वल। उत्तीर्ण नाम उल्लंघित, निर्गत, वराह, वराह पिग्स एक्सेट्रा। वराह यूथानि, यूथम नाम समूहम, समूहः, तेषां ग्रुप। What happened? They were just leaving that ponds because evening has happened, and because of their samuha, as though it was appearing blackened. That is the idea. इतोपि किं भवति? आवास वृक्षोन्मुख बर्हिणानि, बर्हिणी, बर्हि इत्यस्य अर्थः भवति मयूरः। बर्हिणी यत्र सन्ति सः प्रदेशः, अधुना बर्हाणि येषां सन्ति, कुत्र सन्ति ते उच्यते, शब्दः एवम् अस्ति, अयं शब्दः आवास वृक्षोन्मुख बर्हिणानि। आवास वृक्षाणाम् उन्मुखाः बर्हिणाः येषु तेषु इति अर्थः। शामायमानानि मृगाध्यासित शाद्वलानि, शादाः तत्र देशविशेषः, मृगैः अध्यासिता नाम अधिष्ठिता शाद्वलाः, यत्र now where those mrigas are being they are just sitting because of evening. So now there are three things: varaha samuhah, because of them; avasa vrikshonmukha barhini, means there are mayuras, peacocks, etc., and their color they are just like a blue or little bit blackened. And as well as there are harina samuha, and all these color are getting mixed up, and because of that, that vanam is appearing as though that color, their colors. तदेव सह राजा, राजा दिलीपः पल्वलेभ्यः नाम अल्पजलाशयेभ्यः, यत्र अल्पम एव जलं भवति, अल्पजलाशयेभ्यः उत्तीर्णानि, उत्तीर्णानि निर्गतानि, दे आर जस्ट लेफ्ट दैट जलाशय। वराहाणां यूथानि मीन्स व्हाट? कुलानि, कुल मीन्स अगेन समूह। एषु तानि यत्र सन्ति, नाम यत्र तेषां समूहः वर्तते, तादृशानि कुलानि, तादृशानि स्थानानि तया तेभ्यः त्यक्तानि। तादृशं वनं कीदृशं भासते? शामायमानानि वनं भासते। पल्लव उत्तीर्ण वराह यूथानि वनानि पश्यन्, नाउ ऑल दीज आर एडजेक्टिव्स ऑफ वन। वनानि पश्यन् ययौ, कीदृशानि वनानि? पल्वलोत्तीर्ण वराह यूथानि वनानि पश्यन् राजा ययौ। इतोपि कीदृशं वर्तते? अग्रिमं वर्तते आवास वृक्षोन्मुख बर्हिणानि। तस्य अर्थः किं? बर्हाणि येषां सन्ति इति बर्हिणाः मयूराः। बर्हाणि नाम मयूराणि, मयूराः यत्र सन्ति तादृशं वनं, तद्वनम् इति अर्थः। मयूरः बर्हिणः, बर्हि इति अमरकोशः, मयूर इत्यस्य कृते बर्हि, बर्हिणी, बर्हिणः इति अपि शब्दः वर्तते। फलबरहाभ्याम् इनच् प्रत्ययः वक्तव्यः, तत्र इनच् प्रत्ययः उपयुज्यते, तेन बर्हिण इति शब्दः साध्यते, तावदेव। आवास वृक्षाणाम् उन्मुखाः बर्हिणाः येषु वनेषु तानि वनानि इति अर्थः। Now there where peacocks are sitting, or they are just flying in between, that is called, that in that forest, or he was looking at that forest. Third visheshanam is shamayamanani, mrigadhyasit shadvalani shamayamanani. That's how we have to take. Shamayamanani means barah, barhinadi, barhinadi, mali nimnam
Ashamani api shamani bhavanti iti shamayamani. Even though they are not blackened, but still they are getting black. That is how we have to interpret. Ashamayamanani ashamani api shamani bhavanti iti shamayamanani. लोहितादि डाच्यः So how it's not black, but they are getting black? What does that mean? Actually, what happening? Sayankala samayah has happened. Forest is not That's the dula. सायंकाल Because of the duli. ना व्हाट क्या हो रहा है एक्चुअली सूर्य अभी अस्त की ओर जा रहे हैं तो सूर्य अस्त की ओर जाता है तो अपने आप वो वन क्या हो जाता है एकदम ब्लैक एंड हो ही जाता है लेकिन कालिदास जी क्या बोल रहे हैं उनके कारण नहीं हुआ ये जो ग्रुप है एक तो वराह इनका कलर कैसा होता है ब्लैक होता है वैसे ही मयूरों का कलर भी कैसा होता है एकदम नीला एकदम डार्क होता है और वैसे ही जहां मृग एकत्रित होते हैं उनका समूह भी अभी कैसा दिख रहा है डार्कन डार्कन तो अब सारे वर्णों का मिक्सअप हो रहा है और उससे वो वन शोभित हो रहा है फॉरेस्ट शोभित हो रहा है अलग अलग कलरों से तो ऐसे वन को देखते देखते राजा प्रविष्ट हुए वशिष्ठाश्रम में ऐसा एक्चुअली उसका तात्पर्य है हाँ यहाँ वाक्य शित्य आत्मनेपदे शानच शानच प्रत्यय कृत शामायमानानि इति रूपं निर्मितम् मृगैः अध्यासित मृगैः अधिष्ठित इति भवेत् अधिष्ठिताः शाद्वलाः एषु तानि वनानि मृगाध्यासित शाद्वलानि वनानि शादाः शष्पान्येषु देशेषु सन्ति इति शाद्वलाः शष्पश्याम देशाः तत् देशविशेषस्य नामानि तावदेव शाद्वलः शाद्हरिते इति यदि कर्दम शष्पयोः अस्तु तत्र शाद इति मया मम अपि न ज्ञातं किमस्ति शाद इति अहम् एकवारं दृष्ट्वा वदिष्यामि शादः कर्दम शष्पयोः किंचित मया चिन्त्यते एक तो ये तो धान्य विशेष कुछ होगा ऐसा लग रहा है swords इति उच्यते अत्र antelopes were squatting on the swords so there तो कोई ऐसा प्रदेश होगा उसको कदाचित शाद्वल कहा जाता होगा तो इसके बारे में मैं एक बार देखूंगा और आपको बताऊंगा तो वनानी ऐसे वन को देखते देखते राजा वहां से निकले वहां से आगे बढ़े ऐसा तात्पर्य आगे आपीन भारोद वहन प्रयत्नात् दृष्टि गुरुत्वाद् वपुषो नरेन्द्रः उभावलं चक्रतुरञ्चिताभ्यां तपोवनावृत्तिपथं गताभ्यां सो पुनः एकवारम् उपमा दीयते सृष्टिः नाम गौः नरेन्द्रः नाम राजा दिलीपः उभौ अपि दोनों ने भी आपीन भारोद्वहन प्रयत्नात् व्हाट हैपन इन धेनु पक्षे आपीन पीनम नाम स्थूलम आपीन भार नाम स्तनानां भारात् तस्याः उदः भारात् सा प्रयत्नेन तस्याः वहनं करोति इति तत्र गुरुत्वं वर्तते नाम सा प्रसूता अस्ति सायंकाल समये दुग्ध प्रचुरत्वात् तत्र अधुना किंचित गुरुत्वम् आगतं दुग्धेन अथवा तस्याः स्तनाः अधुना प्रसूतत्वात् तत्र गुरुत्वम् अस्ति इति एकः अर्थः नरेन्द्र पक्षे नाम दिलीप पक्षे किम् अस्ति सः एवं कृशः नास्ति तस्य वपुः वपु मध्ये नाम शरीर मध्ये गुरुत्वं वर्तते ही इज अ किंग सो ये ना अच्छे फैमिली से है तो अच्छे होंगे नो स्ट्रांग होंगे खाते पीते घर के हैं तो वपुषः गुरुत्वात् नाम शरीरस्य गुरुत्वात् अंचिताभ्यां गताभ्यां तपोवन वृत्तिपथम अलंचक्रुः मीन्स व्हाट they were adorning that path both were adorning that path धेनु पक्षे किं धेनुः अधुना उदः वहन्ति मंदगामिनी वर्तते अतिशय वेगेन न गच्छति सा मंदं मंदं गच्छति कस्मात् यतोहि तत्र गुरुत्वं वर्तते भारत्वं वर्तते
तद्वदेव वर्णनं कालिदासः मेघदूते करोति। किन्तु अधुना समयः समाप्तप्रायः, निमेषेषु अयं श्लोकं समापयामि। अस्तु, कुत्र गतं? हा, अस्तु, साक्षात् मल्लिनाथं पश्यामः एकनिमेषे। सृष्टिः सकृत् प्रसूता गौ। सृष्टि मतलब अभी अभी उनकी प्रसूति हुई है। सृष्टिः सकृत् प्रसूता गौः इति हलायुधः। नरेन्द्रः उभौ यथाक्रमं क्रमेण आपीनमुदः। आपीनं नाम उदः, दट् वाट् एवर् इति उच्यते खलु, उदः। आपीनस्य भारोद्वहने प्रयत्नात् प्रयासात्, आपीनभारोद्वहन प्रयत्नात् इति शब्दः। वपुषः गुरुत्वात् वपुषः आधिक्यात्, अंचिताभ्यां च उभाभ्यां गताभ्यां गमनाभ्यां, तपोवनात् आवृत्तेः पंथानं तं पंथाः तं तपोवन वृत्तिपथं अलंचक्रुः भूषितवन्तः इति अर्थः। Because of them that path was shining. That is the main meaning. That's it.